हरिः ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। श्रीगुरुभ्यो नमः। अद्य अस्मिन् प्रथमे पाठे वयम् अध्यासभाष्यम् इत्यस्य सारभूतं वस्तु किमस्ति इति पश्यामः। अध्यासः भगवत्पादैः शङ्कराचार्यैः निरूपितः वर्तते। स च यद्यपि प्रस्थानत्रये सर्वत्र निरूपितः तथापि ब्रह्मसूत्रभाष्यस्य आरम्भे अध्यासः निरूपितः, तस्यैव अध्यासभाष्यम् इति नाम आगतमस्ति। अत्र अध्यासः इति पदेन किं लक्षितम्, अध्यासस्य किं लक्षणम् इति चेत् स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति वदन्ति। अस्य उदाहरणं शुक्तौ रजताध्यासः यथा रज्जौ सर्पाध्यासः इति वा। पूर्वदृष्टस्य परत्र अधिष्ठाने आरोपः, अयमेव अध्यासः। तत्र स्मृतिरूपत्वं स्मर्यमाणसदृशः अयं, न तु स्मृतिः, अतः स्मृतिरूपः इति उक्तम्। शुक्तौ यद् रजतम् अध्यस्यते तत् शुक्तौ परत्र अधिष्ठानभूतायां शुक्तिकायां पूर्वदृष्टं, पूर्वं क्वचित् आपणादिषु दृष्टं सत् तद्विषयिणी या स्मृतिः तादृशस्मृतिसदृशम् एव रजतं, स्मर्यमाणसदृशमेव रजतम् आरोप्यते इति अयमेव अध्यासः। अयम् अध्यासः सर्वेषामपि दार्शनिकानां मतानुसारेण अन्यस्य अन्यात्मना अवभासः इति कथ्यते। अतस्मिन् तद्बुद्धिः इति भाष्यकाराः निरूपितवन्तः अग्रे। पुनश्च एते पञ्चख्यातिवादाः भाष्यकारैः प्रदर्शिताः सन्ति। नैके ख्यातिवादाः, ख्यातिः नाम भ्रमज्ञानं, तच्च भ्रमज्ञानं विविधाकारमस्ति इति विविधदार्शनिकानां मतं। यद्यपि भ्रमज्ञानं समानमेव इति उक्तं, तथापि तस्य ज्ञानस्य अनुभवः कथं जायते इति प्रक्रिया या वर्तते तस्यां भेदः। अत एव ख्यातिवादाः पञ्चशास्त्रे प्रसिद्धाः सन्ति, अन्येषु अपि दर्शनेषु प्रसिद्धाः सन्ति एव, अत्र ग्रहणं न क्रियते। आत्मख्यातिरसत्ख्यातिः अख्यातिः ख्यातिरन्यथा तथा निर्वचनीयख्यातिः इत्येतत् ख्यातिपञ्चकम्। एवं प्रकारेण पञ्चविधख्यातिवादाः प्रसिद्धाः सन्ति। आत्मख्यातिः इति विज्ञानवादिबौद्धानाम्, असत्ख्यातिः शून्यवादिबौद्धानाम्, अख्यातिवादः प्राभाकराणां, पुनश्च अन्यथा ख्यातिवादः नैयायिकानां, वेदान्तिनां तु अनिर्वचनीयता ख्यातिवादः। एवं पञ्चख्यातिवादाः प्रसिद्धाः। तत्र एवं शङ्का जाता, भवद्भिः अधिष्ठाने खलु आरोपः भवति इत्युक्तं, तच्च अधिष्ठानं ज्ञातं स्यात्, तदा एव आरोपः सम्भवति, अध्यासः सम्भवति। आत्मा कथं तत्र अधिष्ठानभूतः भवति, यतोहि आत्मनः स्वरूपज्ञानमेव नास्ति किल। पुनश्च भवद्भिरेव उच्यते आत्मा अस्मत्प्रत्ययविषयः, युष्मत्प्रत्ययविषयः नास्ति इति। अतः विषयत्वम् आत्मनः नास्ति चेत् कथम् आत्मनः ज्ञानं स्यात् इति शङ्का। तस्याः समाधानकाले उक्तम्, आत्मनः अपि विषयत्वम् अस्ति एव, आत्मा अस्मत्प्रत्ययविषयः इति वयं वदामः। अतः अपरोक्षत्वादपि आत्मनः अस्मत्प्रत्ययविषयत्वं सिद्ध्यति, प्रत्यगात्मतया प्रसिद्धत्वादपि आत्मनः अस्मत्प्रत्ययविषयत्वं सिद्ध्यति। अयम् अध्यासः किमर्थं निरूपणीयः, किम् अयं दार्शनिकानां केवलं स्वेच्छाविषयः वा इति चेन्न, अनर्थहेतुः अयम्। अतः अस्य अनर्थहेतोः अध्यासस्य कथम् अनर्थहेतुत्वमिति चेत्, वर्णाश्रमवयोवस्थादि अध्यासं पुरस्कृत्य सर्वोपि व्यवहारः प्रवर्तते। अयमेव अध्यासः आत्मविषयकम् अन्यथा ज्ञानं,
मिथ्याज्ञानम् इति वक्तुं शक्यः। अथवा मिथ्याज्ञानेन ईदृशम् अध्यासं वयं प्राप्नुमः इति कार्यकारणभावोऽपि तत्र ग्रहीतुं शक्यः। एवम् अध्यासः अयम्, अस्य अध्यासस्य अनर्थहेतुत्वम् अहमिदं ममेदमिति भावनया युक्तस्य सर्वथा अनुभूयमानं भवति। अतः तन्निवृत्तये उपायः कः इति चेत् शास्त्रेण उच्यते अस्यानर्थहेतोः प्रहाणाय आत्मैकत्वविद्या प्रतिपत्तये सर्वे वेदान्ताः आरभ्यन्ते इति। तर्हि सर्वेषां वेदान्तानाम् आरम्भः आत्मैकत्वविद्या प्रतिपत्तये वर्तते। विद्या प्रतिपत्तिः इति शब्दद्वयमपि समानार्थकं भाति, किन्तु अत्र विद्या नाम आत्मैकत्वादिविज्ञानं यत् शास्त्रात् अस्माभिः प्राप्यते तद्विषयिणी या प्रतिपत्तिः नाम निश्चयात्मिका अन्तःकरणवृत्तिः तत्सिद्ध्यर्थं सर्वेषां वेदान्तानाम् आरम्भः क्रियते इति भाष्यकारैः प्रतिपादितम्। धन्यवादाः। पुनर्मिलामः। अग्रिमं सूत्रमादाय विचारं करिष्यामः। प्रणामाः।